ॐ नमः शिवाय श्रीशिवमङ्गलाष्टकस्तोत्र भवाय चन्द्रचूडाय निर्गुणाय गुणात्मने कालकालाय रुद्राय नीलग्रीवाय मङ्गलं वृषारूढाय भीमाय व्याघ्रचर्माम्बराय च पशूनां पतयतु व्यमयं गौरीकान्ताय मङ्गलं भस्मद्दुलितदेहाय व्यालयज्ञपवीतिने रुद्राक्षमालभूषाय व्योमकेशाय मङ्गलं सूर्यचन्द्राग्निनेत्राय नमः कैलासवासिने सच्चिदानन्दरूपाय प्रमथेशाय मङ्गलं मृत्युञ्जयाय साम्बाय सृष्टिस्थित्यन्तकारिणे त्रम्बकाय सुशान्ताय त्रिलोकेशाय मङ्गलं गङ्गाधराय सोमाय नमो हरिहरात्मने उग्राय त्रिपुरघ्नाय वामदेवाय मङ्गलं सत्यजाताय शर्वाय दिव्यज्ञानप्रदायिने ईशानाय नमस्तुभ्यं भव्यं पञ्चवक्त्राय मङ्गलं सदाशिवस्वरूपाय नमस्तत्पुरुषाय च अघोराय च घोराय महादेवाय मङ्गलं मङ्गलाष्टकमेतद्वै शम्भो यः कीर्तये दिने तस्य मृत्युभयन्नास्ति रोगपीडाभयं तथा